भक्तामरप्रणतमौलिमणिप्रभाणामुद्योतकं दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपाद्युगं युगादवालम्बनं भवजले पततां जनानाम्। यः संस्तुत सकलवाङ्मयतत्त्वबोधादुद्भूत बुद्धिपटुभिः सुरलोकनाथैः स्तोत्रैर्जगत्त्रितय चित्तहरैरुदारैः स्तोष्ये किलाहमपि तं प्रथमं जिनेन्द्रम्। बुद्ध्या विनापि विबुधार्चितपादपीठ स्तोतुं समुद्यतमतिर्विगतत्रपोऽहम् बालं विहाय जलसंस्थितमिन्दुबिम्बमन्य क इच्छति जनसहसा ग्रहीतुम्। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्तेक्षं सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रं को वा तरीतुमलमम्बुनिधिं भुजाभ्याम्। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त। प्रीत्यात्मवीर्यमविचार्य मृगी मृगेन्द्रम् नाभीति किं निजशिशोपरिपालनार्थम्। अल्पश्रुतं श्रुतवतां परिहासधाम त्वदभक्तिरेव मुखरीकुरुते बलान्माम्। यत्कोकिल किल मधो मधुरं विरौति तच्चाम्रचारुकलिकानिकरेकहेतु। त्वत्संस्तवेन भवसन्तति सन्निबद्धम् पापं क्षणाक्षयमुपैति शरीरभाजाम्। आक्रान्तलोकमलिनीलमशेषमाशु सूर्यांशु भिन्नमिव शार्वरमन्धकारम्। मत्वेति नात्त तव संस्तवनं मयेद मारभ्यते तनुधियापि तव प्रभावात्। चेतो हरिष्यति सतां नलिनीदलेषु मुक्ता फलद्युतिमुपैति ननूदबिन्दो। आस्तां तव स्तवनमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। नात्यद्भुतं भुवनभूषणभूतनाथ भूतैर्गुणैर्भुवि भवन्तमभिष्टुवन्त। तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं य इह नात्मसमं करोति। दृष्ट्वा भवन्तमनिमेषविलोकनीयम् नान्यत्र तोषमुपयाति जनस्य चक्षु। पीत्वा पयः शशिकरद्युतिदुग्धसिन्धो क्षारं जलं जलनिधेरसितुं क इच्छेत्। यैषान्तरागरुचिभिः परमाणुभिस्त्वं निर्मापितस्त्रिभुवनैकललामभूत। तावन्त एव खलु तेऽप्यणवः पृथिव्यां यत्ते समानमपरं न हि रूपमस्ति। वक्त्रं क्व ते सुरनरोरगनेत्रहारी निशेषनिर्जित जगत्त्रितयोपमानम्। बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। सम्पूर्णमण्डलशशाकलाकलापशुभ्रा गुणास्त्रिभुवनं तव लङ्घयन्ति। ये संश्रितास्त्रिजगदीश्वरनाथमेकम् कस्तान्निवारयति सञ्चरतो यथेष्टम्। चित्रं किमत्र यदि ते त्रिचाङ्गनाभिर्नीतं मनागपि मनो न विकारमार्गम्। कल्पान्तकालमरुता चलिताचलेन किं मन्दराद्रिशिखरं चलितं कदाचित्। धूमवर्तिरपवर्जिततैलपूर कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि। गम्यो न जातु मरुतां चलिताचलानां दीपोपरस्त्वमसि नाथ जगत्प्रकाश। नास्तं कदाचिदुपयासि न राहुगम्य स्पष्टीकरोषि सहसा युगपज जगन्ति। नाम्भोधरोदर निरुद्ध महाप्रभाव सूर्यातिशायि महिमासि मुनीन्द्रलोके। नित्योदयं दलितमोहमहान्धकारम् रम्यं न राहुवदनस्य न वारिदानाम्। विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतयज्जगदपूर्वशशाङ्कबिम्बम्। किं शर्वरीषु शशिनाहनि विवस्वता वा युष्मन्मुखेन्दुदलितेषु तमं सुनाथ। निष्पन्नशालि वनशालिनि जीवलोके कार्यं कियज्जलधरैरजभारनमैर। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु। तेजोस्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काच शकले किरणाकुलेऽपि। मन्ये वरं हरिहरादय एव दृष्टा दृष्टेषु येषु हृदयं त्वयि तोषमेति। किं वीक्षितेन भवता भुवि येन नान्या कश्चिन्मनोहरति नाथ भवान्तरेऽपि। स्त्रीणां शतानि शतशो जनयन्ति पुत्रा नान्यासुतं त्वदुपमं जननी प्रसूता। सर्वादिशो दधति भानि सहस्ररश्मिं प्राच्येव दिग्जनयति स्फुरदंशुजालम्। त्वामामनन्ति मुनय परमं पुमास मादित्यवर्णममलं तमस्पुरस्तात्। त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्य शिव शिव पदस्य मुनीन्द्रपन्था। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यं ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम्। योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्त। बुद्धस्त्वमेव विबुधार्चितबुद्धिबोधात् त्वं शङ्करोऽसि भुवनत्रयशङ्करत्वात्। धातासि धीर शिवमार्गविधेर्विधानाद् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि। तुभ्यं नमस्त्रिभुवनार्तिहराय नाथ तुभ्यं नमः क्षितितलामलभूषणाय। तुभ्यं नमस्त्रिजगत परमेश्वराय तुभ्यं नमो जिनभवोदधिशोषणाय। को विस्मयोऽत्र यदि नाम गुणैरशेषैस्त्वं संश्रितो निरवकाशतया मुनीश। दोषैरुपात्तविविधाश्रयजातगर्वै स्वप्नान्तरेऽपि न कदाचिदपीक्षितोऽसि। उच्चैरशोक्ततरुसंश्रितमुन्मयूख मा भाति रूपममलं भवतो नितान्तम्। स्पष्टोल्लसत्किरणमस्ततमोवितानम् बिम्बन् रवेरिपयुधर पार्श्ववर्ती। सिंहासने मणिमयूख शिखा विचित्रे विभ्राजते तव वपु कनकावदातम्। बिम्बं वियद् विलसदं सुलतावितानं तुङ्गोदयाद्रिशिरसि सहस्ररश्मि। कुन्दावदाच चामर चारुशोभम् विभ्राजते तव वपु कनधौतकान्तम्। उद्यच्छशाङ्कशुचिनिर्झरवारिधार्मुच्चैस्तटं सुरगिरेरिव शातकौम्भम्। छत्रत्रयं तव विभाति शशाङ्ककान्त मुच्चैस्थितं स्थगितभानुकरप्रतापम्। मुक्ताफलप्रकरजालविवृद्धशोभम् प्रख्यापयत्रिजगतः परमेश्वरत्वम्। गम्भीरताररवपूरितदिग्विभागस्त्रैलोक्यलोकशुभसङ्गमभूतिदक्ष सद्धर्मराज जयघोषण घोषक सङ्ख्ये दुन्दुभिद्रुवनति ते यशस प्रवादी। मन्दार सुन्दर नमेरु सुपारिजात सन्तानकादि कुसुमोत्तर वृष्टिरुद्धा गन्धोद बिन्दु शुभमन्द मरुत्प्रपाता दिव्या दिव पतति ते वचसान्ततिर्वा। शुम्भप्रभावलय भूरि विभा विभोस्ते लोकत्रये द्युतिं तां द्युतिमाक्षिपन्ति। प्रोद्यद्दिवाकर निरन्तर भूरि संख्या दीप्त्या जयत्यपि निशामपि सोम सौम्याम्। स्वर्गापवर्गगम मार्ग विमार्गणेष्ट सद्धर्म तत्त्वकथनैकपटुस्त्रिलोक्या दिव्यध्वनिर्भवति ते विशदार्थ सर्वभाषा स्वभाव परिणाम गुणैः प्रयोज्य। उन्निद्रहें नव पङ्कज पुञ्जकान्ति परयुललसन्नखमयूख शिखाभिरामौ पादौ पदानि तव यत्र जिनेन्द्र धत्त पद्मानि तत्र विबुधा परिकल्पयन्ति। इत्थं यथा तव विभूतिरभूज जिनेन्द्र धर्मोपदेशन विभौ न तथा परस्य। यादृक्प्रभादिनकृत् प्रहतान्धकारा तादृक् कुतो ग्रहगणस्य विकासिनोऽपि। शोतन्मदाविलविलोलकपोलमूल मत्तभ्रमन्द भ्रमरनाद विवृद्धकोपम्। ऐरावताभमिभमुद्धतमापतन्तम् दृष्ट्वा भयं भवति नो भवदाश्रितानाम्। भिन्ने भ्रुकुम्भगलदुज्ज्वल शोणिताक्त मुक्ता फलल प्रकर भूषित भूमिभाग बद्धक्रम क्रमगतं हरिणाधिपोऽपि नाक्रामति क्रमयुगाचल संश्रितं ते। कल्पान्त काल पवनोद्धत वहनिकल्पं दावानलं ज्वलितमुज्ज्वलमुत्स्फुलिङ्गम्। विश्वं जिघत्सुमिव सम्मुखमापतन्तं त्वन्नाम कीर्तन जलं शमयत्यशेषम्। रक्ते क्षणं समदकोकिलकण्ठनीलं क्रोधोद्धतं फणिनमुत्फणमापतन्तम्। आक्रामति क्रमयुगेण निरस्तशङ्कस्त्वन्नाम नागदमनी हृदि यस्य पुंस। वल्गत्तुरङ्गगजगर्जित भीमनादमाजौ बलं बलवतामपि भूपतीनाम्। उद्यद्दिवाकर्मयूक्षिखापविद्धम्। त्वत्कीर्तनात्तं इवाशुभिदामुपैति तदाग्रभिन्नगजशोणितवारिवाह वेगावतारतरणातुरयोध भीमे युद्धे जयं विजित दुर्जय जे पक्षास्त्वत्पाद पङ्कजवनाश्रयिणो लभन्ते। अम्भोनिधौ क्षुभित भीषण नक्रचक्रपाठीन पीठभयदोल्बणवाडवाग्नौ रङ्गत्तरङ्गशिखरस्थितयान पात्रास्त्रासं विहाय भवत् स्मरणाद् व्रजन्ति। उद्भूत भीषण जलोदर भार भुग्ना शोचान्दशामुपगताश्च्युत जीविताशा त्वत्पाद पङ्कजरजोऽमृत दिग्ध देहा मत्र्या भवन्ति मकरध्वज तुल्यरूपा। आपाकण्ठमुरुशृङ्खलवेष्टिताङ्गा गाढं बृहन्निगडकोटिनिघृष्टजङ्घा त्वन्नाम मन्त्रमनिशं मनुजा स्मरन्त स्वद्य स्वयं विगत बन्धभया भवन्ति। मत्तद्विपेन्द्र मृगराजदवानलाहि सङ्ग्राम वारिधि महोदर बन्धनोत्थम् तस्याशु नाशमुपयाति भयं भियेव यस्तावकं स्तवमिमं मतिमानधीते। स्तोत्रस्रजं तव जिनेन्द्र गुणैर्निबद्धां भक्त्या मया विविधवर्णविचित्रपुष्पां धत्ते जनो य इह कण्ठगतामजस्रं तं मानतुङ्गमवशासमुपैति लक्ष्मी। तं मानतुङ्गमवशासमुपैति लक्ष्मी।